कर्णाभ्यां त्रिनेत्रं चारुहासिनी सर्वलक्षणसम्पन्ना मर्धेन्दुकृतशेखरा चतुर्भुजा शङ्खचक्रधरबाला स्वरूपिणी उद्यत त्रिशूल निविघ्ना महिषा सिंहवाहिनी मुक्ता दामल सत्कण्ठा मुनिवि स्तुतिपाठके सिद्धदेवी गणयुक्ता कुमारी विश्वसेविता सर्वकाम प्रदा दुर्गा वरदा भक्तवत्सला सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थ साधके शरणं त्र्यम्बके गौरी नारायणी नमस्तुते। शरणागतदीनाथ परित्राणपरायणी सर्वशास्त्र हरे देवी नारायणी नमस्तुते। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ रदित्यादि पुनः पुण्यं पुण्यतिथौ मम यजमान सुसु कुटुम्ब सपरिवार सुख्यार्थे धनजन गोपलक्ष्मी परिपुण्यार्थे आदित्यादि नवग्रह शान्त्यार्थे धर्म अर्थ काम मोक्ष चतुर्वर्ग फल प्राप्त्यार्थे श्री हाटकेश्वरी पार्वती चरण कमले मानसिक पुष्पांजलि समर्पयामि, निवेदयामि। ହରି ବୋଲ।